Harihi Om Shri Gurubhyo Namaha. This Narayaniyam is recorded by separating each stanza word by word for easy learning and familiarizing. Please share your feedback in the comments. Kindly subscribe and share to others. Om Namo Bhagavate Vasudevaya. Om Namo Narayanaya. Sriman Narayaniyam, Dashakam 46, Shloka 7. Kuhachit vanam, kuhachit vanam, kuhachit vanam, ambuddhihi kvachit, ambuddhihi kvachit, ambuddhihi kvachit. Kuhachit vanamambudhi kvachit, kuhachit vanamambudhi kvachit, kuhachit vanamambudhi kvachit. Kvachit ambham, क्वचित् अम्भ्रम्, क्वचिदम्भ्रम्, क्वचिदम्भ्रम्, क्वचिदम्भ्रम्. कुहचित् रसातलम्, कुहचित् रसातलम्, कुहचित् रसातलम्, कुहचिद् रसातलम्, कुहचिद् रसातलम्. क्वचिदम्भ्रम्, कुहचित् रसातलम्, क्वचिदम्भ्रम्, कुहचित् रसातलम्, क्वचिदम्भ्रम्, कुहचित् रसातलम्. कुहचित् वनमम्भुधिः क्वचित्, क्वचिदम्भ्रम्, कुहचित् रसातलम्. कुहचित् वनमम्भुधिः क्वचित्, क्वचिदम्भ्रम्, कुहचित् रसातलम्. कुहचित् वनमम्भुधिः क्वचित्, क्वचिदम्भ्रम्, कुहचित् रसातलम्. मनुजादनुजाः, मनुजादनुजाः, मनुजादनुजाः. क्वचित्, क्वचित्, क्वचित्. सुरा, सुरा, सुरा. मनुजादनुजा क्वचित् सुरा, मनुजादनुजा क्वचित् सुरा, मनुजादनुजा क्वचित् सुरा. ददृशे किं न, ददृशे किं न, ददृशे किं न. तदा त्वत् आनने, तदा त्वत् आनने, तदा त्वदानने, तदा त्वदानने, तदा त्वदानने. ददृशे किं न तदा त्वदानने, ददृशे किं न तदा त्वदानने, ददृशे किं न तदा त्वदानने. मनुजादनुजा क्वचित् सुरा, ददृशे किं न तदा त्वदानने, मनुजादनुजा क्वचित् सुरा, ददृशे किं न तदा त्वदानने. मनुजादनुजा क्वचित् सुरा, ददृशे किं न तदा त्वदानने. कुहचित् वनमम्भुधिः क्वचित्, क्वचिदम्भ्रम्, कुहचित् रसातलम्. मनुजादनुजा क्वचित् सुरा, ददृशे किं न तदा त्वदानने. कुहचित् वनमम्बुधिः क्वचित्, क्वचिदम्भ्रम्, कुहचित् रसातलम्. मनुजादनुजा क्वचित् सुरा, ददृशे किं न तदा त्वदानने. कुहचित् वनमम्बुधिः क्वचित्, क्वचिदम्भ्रम्, कुहचित् रसातलम्. मनुजादनुजा क्वचित् सुरा, ददृशे किं न तदा त्वदानने. कुहचित् वनमम्बुधिः क्वचित्, क्वचिदम्भ्रम्, कुहचित् रसातलम्. मनुजादनुजा क्वचित् सुरा, ददृशे किं न तदा त्वदानने. कुहचित् वनमम्बुधिः क्वचित्, क्वचिदम्भ्रम्, कुहचित् रसातलम्. मनुजादनुजा क्वचित् सुरा, ददृशे किं न तदा त्वदानने. कुहचित् वनमम्बुधिः क्वचित्, क्वचिदम्भ्रम्, कुहचित् रसातलम्. मनुजादनुजा क्वचित् सुरा,
ददृशे किं न तदा त्वदानने